ॐ नमः सहस्रसूर्येक्षणाय आदिरूपाय नमः। परमभूताय नमः। पुरुहूताय नमः। महासुखाय नमः। महाव्यापिने नमः। महेश्वराय नमः। जगच्चिन्ताय नमः। शान्ताय नमः। सर्वव्यापिने नमः। शङ्कराय नमः। महाघोषाभिघोषाय नमः। ॐ ॐ महाप्रभावं दर्शय दर्शय मम शत्रुं नाशय नाशय। ॐ ॐ हिलि हिलि। ॐ ॐ ॐ मिलि मिलि। ॐ ॐ ॐ भुवि भुवि। विद्युतजिह्वे मम शत्रून् दह दह। ज्वल ज्वल बन्ध बन्ध मथ मथ प्रध्वंसय प्रध्वंसय विनाशय विनाशय। ॐ ग्रस ग्रस पिब पिब नाशय नाशय द्रावय द्रावय त्रासय त्रासय दारय दारय विदारय विदारय। रक्षा त्वत्पमस्मां रक्षां गुरु गुरु। ॐ ॐ रक्ष रक्ष मां साधकं सपरिवारं रक्ष रक्ष। ॐ सर्वे भद्रवेभ्यो महाघौघाग्नि तमवरत विद्युदन्ति कपर्दिना दिव्यं कनकोऽम्बुरुहा विकटमालाधर शितिकण्ठ व्याघ्रजनकृतिभ्रूत कपालकुक्षे केके परमेश्वरप्रिये मम शत्रून् छिन्दि छिन्दि भिन्दि भिन्दि भिन्न भिन्न विदारय विदारय देवपिशाचसुरोरग। गरुडगन्धर्वकिन्नरविद्याधर गणलोकपालांश्च हन हन स्तम्भय स्तम्भय। येन मम साधकस्य सपरिवारकस्य शत्रुस्थानानि। ॐ हिलि हिलि निकृन्तय निकृन्तय। ये सर्वदा मम अविद्या कर्म कुर्वन्ति कारयन्ति तेषामविद्यां स्तम्भय स्तम्भय। भयस्थानं कीलय कीलय ग्रामं कीलय कीलय देशं कीलय कीलय। ॐ विश्वमूर्ते ततमेहसि। ॐ जं जं जं। ॐ ठः ॐ ठः। मम शत्रूणां विद्यां स्तम्भय स्तम्भय। ॐ जः ॐ जः। ॐ ठः ॐ ठः। मम शत्रूणां शिरस्तम्भय। एवं नेत्रे कर्णौ मुखं कण्ठं पादौ हस्तौ गुह्यमिन्द्राणि कुटुम्बानि एतास्थानं कीलय कीलय ज्ञानं कीलय कीलय। एवं मलदेशां घातय ठः ठः। ॐ सर्वसिद्धे महाभागे साधकस्य सपरिवारकस्य शान्तिं कुरु कुरु स्वाहा। ॐ जः ॐ जः। ॐ ठः ॐ ठः। ॐ हुं फट् फट् स्वाहा। ॐ यं ॐ यं। ॐ रं ॐ रं। ॐ लं ॐ लं। ॐ वं ॐ वं। ॐ हुं फट् फट् स्वाहा। प्रत्यङ्गिरे अमुकस्य साधकस्य सपरिवारकस्य मम रक्षां कुरु कुरु स्वाहा। ॐ जः ॐ जः। ॐ ठः ॐ ठः। ॐ हुं फट् फट् स्वाहा। ॐ नमो भगवते वेतालिनी दुष्टचण्डालिनी त्रिशूलवज्राङ्कुशधारिणी सुधीरमांसभक्षिणी कपालखट्वाङ्गवज्रासिधारिणी साधकस्य मम शत्रूं दह दह पच पच मथ मथ मर्दय मर्दय तापय तापय शोषय शोषय उत्सादय उत्सादय विध्वंसय विध्वंसय विदारय विदारय हन हन बल बल धम धम सर्वदुष्टसत्त्वान् नाशय नाशय। तं ग्रस पिब पिब। ॐ फट् स्वाहा। ॐ दंष्ट्राकरालिनी मम साधकस्य सपरिवारकस्य मन्त्र तन्त्र यन्त्र विष चूर्ण शस्त्राभिचार सर्वोपद्रवादि येन कृतं कारितं कुरुते कारयति करिष्यति वा तान् सर्वान् दुष्टान् हन हन प्रत्यङ्गिरे भक्ष भक्ष मां साधकं सपरिवारस्य रक्ष रक्ष स्वाहा। ॐ स्प्रें स्प्रें हुं फट् स्वाहा स्वाहा। ॐ ब्रह्माणि माहेश्वरी कौमारी नारसिंही वैष्णवी वाराही इंद्राणी चामुंडा चंडिका सुंदरी। ॐ ऐं ह्रीं श्रीं ब्रह्माणि मम शिरसि रक्ष रक्षां कुरु कुरु स्वाहा। ॐ ॐ फट् फट् स्वाहा। ॐ ॐ ॐ ॐ ॐ ऐं ह्रीं श्रीं माहेश्वरी मम नेत्रे रक्ष रक्ष स्वाहा। ॐ स्प्रें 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 हुं हुं फट् फट् स्वाहा। ॐ ॐ ॐ ॐ ॐ ऐं ह्रीं श्रीं कौमारी मम वक्त्रं रक्ष रक्ष स्वाहा। ॐ ॐ स्प्रें स्प्रें हुं हुं फट् फट् स्वाहा। ॐ ॐ ॐ ॐ ॐ ऐं ह्रीं श्रीं नारसिंहे मम बाहू रक्ष रक्ष स्वाहा। ॐ ॐ स्प्रें स्प्रें हुं हुं फट् फट् स्वाहा। ॐ ऐं ह्रीं श्रीं कौमारी मम वक्त्रं रक्ष रक्ष स्वाहा। ॐ स्प्रें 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 हुं हुं फट् फट् स्वाहा। ॐ ॐ ॐ ॐ ॐ ऐं ह्रीं श्रीं नारसिंहे मम बाहू रक्ष रक्ष स्वाहा। ॐ ॐ स्प्रें स्प्रें हुं हुं फट् फट् स्वाहा। ॐ ॐ ॐ ॐ ॐ ऐं ह्रीं श्रीं वैष्णवे मम हृदयं रक्ष रक्ष स्वाहा। ॐ ॐ स्प्रें स्प्रें हुं हुं फट् फट् स्वाहा। ॐ ॐ ॐ ऐं ह्रीं श्रीं वाराहे मम कण्ठं रक्ष रक्ष स्वाहा। ॐ ॐ स्प्रें स्प्रें हुं हुं फट् फट् स्वाहा। ॐ ॐ ॐ ॐ ॐ ऐं ह्रीं श्रीं इंद्राणी मम नाभिं रक्ष रक्ष स्वाहा। ॐ ॐ ॐ स्प्रें स्प्रें हुं हुं फट् स्वाहा। ॐ ॐ ॐ ॐ ऐं ह्रीं श्रीं चामुण्डे मम गुह्यं रक्ष रक्ष स्वाहा। ॐ ॐ स्प्रें स्प्रें हुं हुं फट् फट् स्वाहा। ॐ ॐ ॐ ॐ ॐ ऐं ह्रीं श्रीं चण्डिके मम जिह्वे रक्ष रक्ष मां स्वाहा। ॐ ॐ स्प्रें स्प्रें हुं हुं फट् स्वाहा। ॐ ॐ ॐ ॐ ऐं ह्रीं श्रीं सुन्दरी मम पादौ रक्ष रक्ष स्वाहा। ॐ ॐ स्प्रें स्प्रें हुं फट् स्वाहा। ॐ ॐ ॐ ॐ ॐ ऐं ह्रीं श्रीं प्रत्यङ्गिरे मम सर्वाङ्गं रक्ष रक्ष स्वाहा। स्तम्भिनी मिहिनी चैव जृम्भिनी द्राविणी तथा क्षोभिणी ब्राह्मणी रौद्री तथा संहारिणी तथा शक्तयः क्रमयोगेन शत्रुपक्षे निषेविताः साधिता साधकाग्रेन्द्र सर्वशत्रुविनाशिकाः। ॐ स्तम्भिनी स्प्रें स्प्रें मम शत्रुं स्तम्भय स्तम्भय। ॐ मोहिनी स्प्रें स्प्रें मम शत्रुन् मोहय मोहय। ॐ जृम्भिनी स्प्रें स्प्रें मम शत्रुन् जृम्भय जृम्भय। ॐ द्राविणी स्प्रें स्प्रें मम शत्रुं द्रावय द्रावय। ॐ क्षोभिणी स्प्रें स्प्रें मम शत्रुं क्षोभय क्षोभय। ॐ भ्रामरी स्प्रें स्प्रें मम शत्रुं भ्रामय भ्रामय। ॐ रौद्रिणी स्प्रें स्प्रें मम शत्रुं दारय दारय। ॐ संहारिणी स्प्रें स्प्रें मम शत्रुं संहारय संहारय। ॐ ॐ प्रत्यङ्गिरे स्प्रें स्प्रें कटदंष्ट्रे ह्रीं स्प्रें स्प्रें हेत्कारिणी मम शत्रून् छेदय छेदय खादय खादय सर्वदुष्टान् मारय मारय। खड्गेन छिन्दि छिन्दि भिन्दि भिन्दि कीलि कीलि किचि किचि पिब पिब रुधिरं स्प्रौं स्प्रौं काली काली महाकाली भ्रां ह्रीं फट् अष्टोत्तरशतं जापो मन्त्रास्याय प्रकृतिताः। ऋषयस्तु भैरवो नाम छन्दोनुष्टप्रकृतितं देवतादिशिकेरुक्ता नाम्नां प्रत्यङ्गिरेति च कूर्चवीर्जय षडङ्गानि कल्पजे साधकोत्तमाः। बीजमन्त्रे जिधायैव चिताग्रौ तु क्षपेत्ततः सर्वे कृष्णोपचारैस्तु ध्यादेद्वैकालिकां शुभाम्। ऊर्ध्वं करालडमरुं त्रिशूलं संभिविञ्चन्द्रा कलावतंसा गघ्नोरकेशिशतः भीमदंष्ट्रा भूते भवेयं मम भद्रकाली। एवं ध्यात्वा जपे मन्त्रं विषं तेवतिवासरं शत्रूणां नाशनं हेतात् प्रकरोक्तं सुनिश्चितः। अष्टम्यामर्धरात्रौ च शरत्काले महानिशे अवाहिता चैव काले वत्तक्षणात् सिद्धिदा भवेत्। सर्वोपहारसम्पन्ना वस्त्ररत्नफलादिभिः पुष्पैष्टरक्तवर्णैश्च ध्यायेत् कालीं कलापरां। वर्षां दुर्घम् अजं मेषं मृगवातं तथा विधि दद्यात् पूर्वं महाशान्ये जपं पश्चात् समापरेत। असत्मा सिद्धता काले सत्यं सत्यं वदाम्यहं मूलमन्त्रेण रात्रौ चोत् कुर्यात् समाहितः। मसूरीलाजानैश्चैव सर्पैश्वै मानवो भवेत्। महाभये गदे चैव न भयं विद्यते क्वचित्। पिण्डं समादाय गोलकं कारयेत् ततः मध्ये नामाङ्कितं कृत्वा शत्रूणां पुत्तले ततः। एकायितं जपं कृत्वा त्रिरात्रं मरणं रिपोः। महाज्वाला भवेत् तस्य सप्तताम्रशलाकया गुरुद्वारे प्रविन्यस्य सप्ताहान्मरणो रिपोः। विद्यनामुत्तवा विद्या पठिता पठिता नरेः लिखित्वा च करौ कण्ठे बाहो शिरसि धारयेत्। मुच्यते सर्वपापेभ्यो नापमृत्यु कदाचनः। ॐ नमः सहस्रसूर्येक्षणाय आदिरूपाय नमः। परमभूताय नमः। पुरुहूताय नमः। महासुखाय नमः। महाव्यापिने नमः। महेश्वराय नमः। जगच्चिन्ताय नमः। शान्ताय नमः। सर्वव्यापिने नमः। शङ्कराय नमः। महाघोषाभिघोषाय नमः। ॐ ॐ महाप्रभावं दर्शय दर्शय मम शत्रुं नाशय नाशय। ॐ ॐ हिलि हिलि। ॐ ॐ ॐ मिलि मिलि। ॐ ॐ ॐ भुवि भुवि। विद्युतजिह्वे मम शत्रून् दह दह। ज्वल ज्वल बन्ध बन्ध मथ मथ प्रध्वंसय प्रध्वंसय विनाशय विनाशय। ॐ ग्रस ग्रस पिब पिब नाशय नाशय द्रावय द्रावय त्रासय त्रासय दारय दारय विदारय विदारय। रक्षा त्वत्मम रक्षां गुरु गुरु। ॐ ॐ रक्ष रक्ष मां साधकं सपरिवारं रक्ष रक्ष। ॐ सर्वे भद्रवेभ्यो महाघौघाग्नि तमवरत विद्युदन्ति कपर्दिना दिव्यं कनकोऽम्बुरुहा विकटमालाधर शितिकण्ठ व्याघ्रजनकृतिभ्रूत कपालकुक्षे केके परमेश्वरप्रिये मम शत्रून् छिन्दि छिन्दि भिन्दि भिन्दि भिन्न भिन्न विदारय विदारय देवपिशाचसुरोरग गरुडगन्धर्वकिन्नरविद्याधर गणलोकपालांश्च हन हन स्तम्भय स्तम्भय। येन मम साधकस्य सपरिवारकस्य शत्रुस्थानानि। ॐ हिलि हिलि निकृन्तय निकृन्तय। ये सर्वदा मम अविद्या कर्म कुर्वन्ति कारयन्ति तेषामविद्यां स्तम्भय स्तम्भय भयस्थानं कीलय कीलय ग्रामं कीलय कीलय देशं कीलय कीलय। ॐ विश्वमूर्ते ततमेहसि। ॐ जं जं जं। ॐ ठः ॐ ठः। मम शत्रूणां विद्यां स्तम्भय स्तम्भय। ॐ जः ॐ जः। ॐ ठः ॐ ठः। मम शत्रूणां शिरस्तम्भय। एवं नेत्रे कर्णौ मुखं कण्ठं पादौ हस्तौ गुह्यमिन्द्राणि कुटुम्बानि एतास्थानं कीलय कीलय ज्ञानं कीलय कीलय। एवं मलदेशां घातय ठः ठः। ॐ सर्वसिद्धे महाभागे साधकस्य सपरिवारकस्य शान्तिं कुरु कुरु स्वाहा। ॐ जः ॐ जः। ॐ ठः ॐ ठः। ॐ हुं फट् फट् स्वाहा। ॐ यं ॐ यं ॐ रं ॐ रं ॐ लं ॐ लं ॐ वं ॐ वं ॐ हुं फट् फट् स्वाहा। प्रत्यङ्गिरे अमुकस्य साधकस्य सपरिवारकस्य मम रक्षां गुरु गुरु स्वाहा। ॐ जः ॐ जः ॐ ठः ॐ ठः ॐ हुं फट् फट् स्वाहा। ॐ नमो भगवते वेतालिनी दुष्टचण्डालिनी त्रिशूलवज्राङ्कुशधारिणी सुधीरमांसभक्षिणी कपालखट्वाङ्गवज्रासिधारिणी साधकस्य मम शत्रूं दह दह पच पच मथ मथ मर्दय मर्दय तापय तापय शोषय शोषय उत्सादय उत्सादय विध्वंसय विध्वंसय विदारय विदारय हन हन बल बल धम धम सर्वदुष्टसत्त्वान् नाशय नाशय तं ग्रस पिब पिब। ॐ फट् स्वाहा। ॐ दंष्ट्राकरालिनी मम साधकस्य सपरिवारकस्य मन्त्र तन्त्र यन्त्र विष चूर्ण शस्त्राभिचार सर्वोपद्रवादि येन कृतं कारितं कुरुते कारयति करिष्यति वा तान् सर्वान् दुष्टान् हन हन प्रत्यङ्गिरे भक्ष भक्ष मां साधकं सपरिवारस्य रक्ष रक्ष स्वाहा। ॐ स्प्रें स्प्रें हुं फट् स्वाहा स्वाहा। ॐ ब्रह्माणि माहेश्वरी कौमारी नारसिंहे वैष्णवी वाराही इंद्राणी चामुंडा चंडिका सुंदरी। ॐ ऐं ह्रीं श्रीं ब्रह्माणि मम शिरसि रक्ष रक्षां गुरु गुरु स्वाहा। ॐ ॐ फट् फट् स्वाहा। ॐ ॐ ॐ ॐ ॐ ऐं ह्रीं श्रीं माहेश्वरी मम नेत्रे रक्ष रक्ष स्वाहा। ॐ स्प्रें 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 हुं हुं फट् फट् स्वाहा। ॐ ॐ ॐ ॐ ॐ ऐं ह्रीं श्रीं कौमारी मम वक्त्रं रक्ष रक्ष स्वाहा। ॐ ॐ स्प्रें स्प्रें हुं हुं फट् फट् स्वाहा। ॐ ॐ ॐ ॐ ॐ ऐं ह्रीं श्रीं नारसिंहे मम बाहू रक्ष रक्ष स्वाहा। ॐ ॐ स्प्रें स्प्रें हुं हुं फट् फट् स्वाहा। ॐ ऐं ह्रीं श्रीं कौमारी मम वक्त्रं रक्ष रक्ष स्वाहा। ॐ स्प्रें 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 हुं हुं फट् फट् स्वाहा। ॐ ॐ ॐ ॐ ॐ ऐं ह्रीं श्रीं नारसिंहे मम बाहू रक्ष रक्ष स्वाहा। ॐ ॐ स्प्रें स्प्रें हुं हुं फट् फट् स्वाहा। ॐ ॐ ॐ ॐ ॐ ऐं ह्रीं श्रीं वैष्णवे मम हृदयं रक्ष रक्ष स्वाहा। ॐ ॐ स्प्रें स्प्रें हुं हुं फट् फट् स्वाहा। ॐ ॐ ॐ ऐं ह्रीं श्रीं वाराही मम कण्ठं रक्ष रक्ष स्वाहा। ॐ ॐ स्प्रें स्प्रें हुं हुं फट् फट् स्वाहा। ॐ ॐ ॐ ॐ ॐ ऐं ह्रीं श्रीं इन्द्राणी मम नाभिं रक्ष रक्ष स्वाहा। ॐ ॐ ॐ स्प्रें स्प्रें हुं हुं फट् स्वाहा। ॐ ॐ ॐ ॐ ऐं ह्रीं श्रीं चामुण्डे मम गुह्यं रक्ष रक्ष स्वाहा। ॐ ॐ स्प्रें स्प्रें हुं हुं फट् फट् स्वाहा। ॐ ॐ ॐ ॐ ॐ ऐं ह्रीं श्रीं चण्डिके मम जिह्वे रक्ष रक्ष मां स्वाहा। ॐ ॐ स्प्रें स्प्रें हुं हुं फट् स्वाहा। ॐ ॐ ॐ ॐ ऐं ह्रीं श्रीं सुन्दरी मम पादौ रक्ष रक्ष स्वाहा। ॐ ॐ स्प्रें स्प्रें हुं फट् स्वाहा। ॐ ॐ ॐ ॐ ॐ ऐं ह्रीं श्रीं प्रत्यङ्गिरे मम सर्वाङ्गं रक्ष रक्ष स्वाहा। स्तम्भिनी मिहिनी चैव जृम्भिनी द्राविणी तथा क्षोभिणी ब्राह्मणी रौद्री तथा संहारिणी तथा शक्तयः क्रमयोगेन शत्रुपक्षे निषेविताः साधिता साधकाग्रेन्द्र सर्वशत्रुविनाशिकाः। ॐ स्तम्भिनी स्प्रें स्प्रें मम शत्रुं स्तम्भय स्तम्भय। ॐ मोहिनी स्प्रें स्प्रें मम शत्रुन् मोहय मोहय। ॐ जृम्भिनी स्प्रें स्प्रें मम शत्रुन् जृम्भय जृम्भय। ॐ द्राविणी स्प्रें स्प्रें मम शत्रुं द्रावय द्रावय। ॐ क्षोभिणी स्प्रें स्प्रें मम शत्रुं क्षोभय क्षोभय। ॐ भ्रामरी स्प्रें स्प्रें मम शत्रुं भ्रामय भ्रामय। ॐ रौद्रिणी स्प्रें स्प्रें मम शत्रुं दारय दारय। ॐ संहारिणी स्प्रें स्प्रें मम शत्रुं संहारय संहारय। ॐ ॐ प्रत्यङ्गिरे स्प्रें स्प्रें कटदंष्ट्रे ह्रीं स्प्रें स्प्रें हेत्कारिणी मम शत्रून् छेदय छेदय। खादय खादय सर्वदुष्टान् मारय मारय। खड्गेन छिन्दि छिन्दि भिन्दि भिन्दि कीली कीली किचि किचि पिब पिब। रुधिरं स्प्रौं स्प्रौं काली काली महाकाली भ्रां ह्रीं फट्। अष्टोत्तरशतं जापो मन्त्रास्याय प्रकृतिताः। ऋषयस्तु भैरवो नाम छन्दोनुष्टप्रकृतितं। देवतादिशिकेरुक्ता नाम्नां प्रत्यङ्गिरेति च। कूर्चवीर्यषडङ्गानि कल्पजे साधकोत्तमाः। बीजमन्त्रे जिधायैव चिताग्रौ तु क्षपेत्ततः। सर्वे कृष्णोपचारैस्तु ध्यादेत् वैकालिकां शुभाम्। ऊर्ध्वं करालडमरुं त्रिशूलं संभिविञ्चन्द्रा कलावतं सा गघ्नोरकेशिशतः भीमदंष्ट्रा भूते भवेयं मम भद्रकाली। एवं ध्यात्वा जपे मन्त्रं विषं तेवतिवासरं शत्रूणां नाशनं हेतात् प्रकरोक्तं सुनिश्चितः। अष्टम्यामर्धरात्रौ च शरत्काले महानिशे अवाहिता चैव काले वत्तक्षणात् सिद्धिदा भवेत्। सर्वोपहारसम्पन्ना वस्त्ररत्नफलादिभिः पुष्पैष्टरक्तवर्णैश्च ध्यायेत् कालीं कलापराम्। वर्षां दूर्घम् अजं मेषं मृगवातं तथा विधि दद्यात् पूर्वं महाशान्ये जपं पश्चात् समापरेत। असत्मा सिद्धता काले सत्यं सत्यं वदाम्यहं। मूलमन्त्रेण रात्रौ चोत् कुर्यातिति समाहितः। मसूरीलाजानैश्चैव सर्पैश्वै मानवो भवेत्। महाभये गदे चैव न भयं विद्यते क्वचित्। पिण्डं समादाय गोलकं कारयेत् ततः। मध्ये नामाङ्कितं कृत्वा शत्रूणां पुत्तले ततः। एकायितं जपं कृत्वा त्रिरात्रं मरणं रिपोः। महाज्वाला भवेत् तस्य सप्तताम्रशलाकया। गुरुद्वारे प्रविन्यस्य सप्ताहान्मरणो रिपोः। विद्यनामत्यवा विद्या पठिता पठिता नरेः। लिखित्वा च करौ कण्ठे बाहो शिरसि धारयेत। मुच्यते सर्वपापेभ्यो नाम मृत्यु कदाचनः। ॐ नमः सहस्रसूर्येक्षणाय आदिरूपाय नमः। परमभूताय नमः। पुरुहूताय नमः। महासुखाय नमः। महाव्यापिने नमः। महेश्वराय नमः। जगच्चिन्ताय नमः। शान्ताय नमः। सर्वव्यापिने नमः। शङ्कराय नमः। महाघोषाभिघोषाय नमः। ॐ ॐ महाप्रभावं दर्शय दर्शय मम शत्रुं नाशय नाशय। ॐ ॐ हिलि हिलि। ॐ ॐ ॐ मिलि मिलि। ॐ ॐ ॐ भुवि भुवि। विद्युतजिह्वे मम शत्रून् दह दह। ज्वल ज्वल बन्ध बन्ध मथ मथ प्रध्वंसज प्रध्वंसज विनाशय विनाशय। ॐ ग्रस ग्रस पिब पिब नाशय नाशय द्रावय द्रावय त्रासय त्रासय दारय दारय विदारय विदारय। रक्ष त्वत्ममस्मां रक्षां गुरु गुरु। ॐ ॐ रक्ष रक्ष मां साधकं सपरिवारं रक्ष रक्ष। ॐ सर्वे भद्रवेभ्यो महाघौघाग्नि समवरत विद्युदन्ति कपर्दिना दिव्यं कनकोऽम्बुरुहा विकटमालाधर शितिकण्ठ व्याघ्रजनकृतिभ्रूत कपालकुक्षे केके परमेश्वरप्रिये मम शत्रून् छिन्दि छिन्दि। भिन्दि भिन्दि भिन्न भिन्न विदारय विदारय देवपिशाचसुरोरग। गरुड गन्धर्व किन्नर विद्याधर गणलोकपालांश्च हन हन स्तंभय स्तंभय येन मम साधकस्य सपरिवारकस्य शत्रुस्थानानि। ॐ हिलि हिलि निकृन्तय निकृन्तय ये सर्वदा मम अविद्या कर्म कुर्वन्ति कारयन्ति तेषामविद्यां स्तंभय स्तंभय भयस्थानं कीलय कीलय ग्रामं कीलय कीलय देशं कीलय कीलय। ॐ विश्वमूर्ते ततमेहसि। ॐ जं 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 ॐ ठः मम शत्रूणां विद्यां स्तंभय स्तंभय। ॐ जः ॐ जः ॐ ठः मम शत्रूणां शिरस्तंभय। एवं नेत्रे कर्णौ मुखं कण्ठं पादौ हस्तौ गुह्यमिन्द्राणि कुटुम्बानि एतास्थानं कीलय कीलय ज्ञानं कीलय कीलय। एवं मलदेशां घातय ठः ठः। ॐ सर्वसिद्धे महाभागे साधकस्य सपरिवारकस्य शान्तिं कुरु कुरु स्वाहा। ॐ जः ॐ जः ॐ ठः ॐ हुं फट् फट् स्वाहा। ॐ यं ॐ यं ॐ रं ॐ रं ॐ लं ॐ लं ॐ वं ॐ वं ॐ हुं फट् फट् स्वाहा। प्रत्यङ्गिरे अमुकस्य साधकस्य सपरिवारकस्य मम रक्षां कुरु कुरु स्वाहा। ॐ जः ॐ जः ॐ ठः ॐ हुं फट् फट् स्वाहा। ॐ नमो भगवते वेतालिनी दुष्टचण्डालिनी त्रिशूलवज्राङ्कुशधारिणी सुधीरमांसभक्षिणी कपालखट्वाङ्गवज्रासिधारिणी साधकस्य मम शत्रूं दह दह पच पच मथ मथ मर्दय मर्दय तापय तापय शोषय शोषय उत्सादय उत्सादय विध्वंसय विध्वंसय विदारय विदारय हन हन बल बल धम धम सर्वदुष्टसत्त्वान् नाशय नाशय तं ग्रस पिब पिब। ॐ फट् स्वाहा। ॐ दंष्ट्राकरालिनी मम साधकस्य सपरिवारकस्य मन्त्र तन्त्र यन्त्र विष चूर्ण शस्त्राभिचार सर्वोपद्रवादि येन कृतं कारितं कुरुते कारयति करिष्यति वा तान् सर्वान् दुष्टान् हन हन प्रत्यङ्गिरे भक्ष भक्ष मां साधकं सपरिवारस्य रक्ष रक्ष स्वाहा। ॐ स्प्रें स्प्रें हुं फट् स्वाहा स्वाहा। ॐ ब्रह्माणि माहेश्वरी कौमारी नारसिंहे वैष्णवी वाराही इंद्राणी चामुंडा चंडिका सुंदरी। ॐ ऐं ह्रीं श्रीं ब्रह्माणि मम शिरसि रक्ष रक्षां कुरु कुरु स्वाहा। ॐ ॐ फट् फट् स्वाहा। ॐ ॐ ॐ ॐ ॐ ऐं ह्रीं श्रीं माहेश्वरी मम नेत्रे रक्ष रक्ष स्वाहा। ॐ स्प्रें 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 हुं हुं फट् फट् स्वाहा। ॐ ॐ ॐ ॐ ॐ ऐं ह्रीं श्रीं कौमारी मम वक्त्रं रक्ष रक्ष स्वाहा। ॐ ॐ स्प्रें स्प्रें हुं हुं फट् फट् स्वाहा। ॐ ॐ ॐ ॐ ॐ ऐं ह्रीं श्रीं नारसिंहे मम बाहू रक्ष रक्ष स्वाहा। ॐ ॐ स्प्रें स्प्रें हुं हुं फट् फट् स्वाहा। ॐ ऐं ह्रीं श्रीं कौमारी मम वक्त्रं रक्ष रक्ष स्वाहा। ॐ स्प्रें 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 हुं हुं फट् फट् स्वाहा। ॐ ॐ ॐ ॐ ॐ ऐं ह्रीं श्रीं नारसिंहे मम बाहू रक्ष रक्ष स्वाहा। ॐ ॐ स्प्रें स्प्रें हुं हुं फट् फट् स्वाहा। ॐ ॐ ॐ ॐ ॐ ऐं ह्रीं श्रीं वैष्णवे मम हृदयं रक्ष रक्ष स्वाहा। ॐ ॐ स्प्रें स्प्रें हुं हुं फट् फट् स्वाहा। ॐ ॐ ॐ ऐं ह्रीं श्रीं वाराही मम कण्ठं रक्ष रक्ष स्वाहा। ॐ ॐ स्प्रें स्प्रें हुं हुं फट् फट् स्वाहा। ॐ ॐ ॐ ॐ ॐ ऐं ह्रीं श्रीं इंद्राणी मम नाभिं रक्ष रक्ष स्वाहा। ॐ ॐ ॐ स्प्रें स्प्रें हुं हुं फट् स्वाहा। ॐ ॐ ॐ ॐ ऐं ह्रीं श्रीं चामुण्डे मम गुह्यं रक्ष रक्ष स्वाहा। ॐ ॐ स्प्रें स्प्रें हुं हुं फट् फट् स्वाहा। ॐ ॐ ॐ ॐ ॐ ऐं ह्रीं श्रीं चण्डिके मम जिह्वे रक्ष रक्ष मां स्वाहा। ॐ ॐ स्प्रें स्प्रें हुं हुं फट् स्वाहा। ॐ ॐ ॐ ॐ ऐं ह्रीं श्रीं सुन्दरे मम पादौ रक्ष रक्ष स्वाहा। ॐ ॐ स्प्रें स्प्रें हुं फट् स्वाहा। ॐ ॐ ॐ ॐ ॐ ऐं ह्रीं श्रीं प्रत्यङ्गिरे मम सर्वाङ्गं रक्ष रक्ष स्वाहा। स्तम्भिनी मिहिनी चैव जृम्भिनी द्राविणी तथा क्षोभिणी ब्राह्मणी रौद्री तथा संहारिणी तथा शक्तयः क्रमयोगेन शत्रुपक्षे निषेविताः साधिता साधकाग्रेन्द्र सर्वशत्रुविनाशिकाः। ॐ स्तम्भिनी स्प्रें स्प्रें मम शत्रुं स्तम्भय स्तम्भय। ॐ मोहिनी स्प्रें स्प्रें मम शत्रुन्मोहय मोहय। ॐ जृम्भिनी स्प्रें स्प्रें मम शत्रुं जृम्भय जृम्भय। ॐ द्राविणी स्प्रें स्प्रें मम शत्रुं द्रावय द्रावय। ॐ क्षोभिणी स्प्रें स्प्रें मम शत्रुं क्षोभय क्षोभय। ॐ भ्रामरी स्प्रें स्प्रें मम शत्रुं भ्रामय भ्रामय। ॐ रौद्रिणी स्प्रें स्प्रें मम शत्रुं दारय दारय। ॐ संहारिणी स्प्रें स्प्रें मम शत्रुं संहारय संहारय। ॐ ॐ प्रत्यङ्गिरे स्प्रें स्प्रें कटदंष्ट्रे ह्रीं स्प्रें स्प्रें हेत्कारिणी मम शत्रून् छेदय छेदय खादय खादय सर्वदुष्टान् मारय मारय। खड्गेन छिन्दी छिन्दी भिन्दी भिन्दी कीली कीली किचि किचि पिब पिब रुधिरं स्प्रौं स्प्रौं काली काली महाकाली भ्रां ह्रीं फट् अष्टोत्तरशतं जापो मन्त्रास्याय प्रकृतिताः। ऋषयस्तु भैरवो नाम छन्दोनुष्टप्रकृतितं देवतादिशिकैरुक्ता नाम्नां प्रत्यङ्गिरेति च कूर्चवीर्जय षडङ्गानि कल्पजे साधकोत्तमाः। बीजमन्त्रे जिधायैव चिताग्रौ तु क्षपेत्ततः सर्वे कृष्णोपचारैस्तु ध्यादेद्वैकालिकां शुभाम्। ऊर्ध्वं करालडमरुं त्रिशूलं संभिविञ्चन्द्रा कलावतं सा गघ्नोरकेशिशतः भीमदंष्ट्रा भूते भवेयं मम भद्रकाली। एवं ध्यात्वा जपे मन्त्रं विषं तेवतिवासरं शत्रूणां नाशनं हेतात् प्रकरोक्तं सुनिश्चितः। अष्टम्यामर्धरात्रौ च शरत्काले महानिशे अवाहिता चैव काले वत्तक्षणात् सिद्धिदा भवेत्। सर्वोपहारसम्पन्ना वस्त्ररत्नफलादिभिः पुष्पैष्टरक्तवर्णैश्च ध्यायेत् कालीं कलापरां। वर्षां दूर्घम् अजं मेषं मृगवातं तथा विधि दद्यात् पूर्वं महाशान्ये जपं पश्चात् समापरेत। असक्मा सिद्धता काले सत्यं सत्यं वदाम्यहं मूलमन्त्रेण रात्रौ चोत् कुर्यातिति समाहितः। मसूरीलाजानैश्चैव सर्पैश्वै मानवो भवेत्। महाभये गदे चैव न भयं विद्यते क्वचित्। पिण्डं समादाय गोलकं कारयेत् ततः मध्ये नामाङ्कितं कृत्वा शत्रूणां पुत्तले ततः। एकायितं जपं कृत्वा त्रिरात्रं मरणं रिपोः। महाज्वाला भवेत् तस्य सप्तताम्रशलाकया गुरुद्वारे प्रविन्यस्य सप्ताहान्मरणो रिपोः। विद्यनामत्यवा विद्या पठिता पठिता नरेः। लिखित्वा च करौ कण्ठे बाहो शिरसि धारयेत। मुच्यते सर्वपापेभ्यो नाम मृत्यु कदाचनः। ॐ नमः सहस्रसूर्येक्षणाय आदिरूपाय नमः। परमभूताय नमः। पुरुहूताय नमः। महासुखाय नमः। महाव्यापिने नमः। महेश्वराय नमः। जगच्चिन्ताय नमः। शान्ताय नमः। सर्वव्यापिने नमः। शङ्कराय नमः। महाघोषाभिघोषाय नमः। ॐ ॐ महाप्रभावं दर्शय दर्शय मम शत्रुं नाशय नाशय। ॐ ॐ हिलि हिलि। ॐ ॐ ॐ मिलि मिलि। ॐ ॐ ॐ भुवि भुवि। विद्युतजिह्वे मम शत्रून् दह दह। ज्वल ज्वल बन्ध बन्ध मथ मथ प्रध्वंसज प्रध्वंसज विनाशय विनाशय। ॐ ग्रस ग्रस पिब पिब नाशय नाशय द्रावय द्रावय त्रासय त्रासय दारय दारय विदारय विदारय। रक्षा त्वत्ममस्मां रक्षां गुरु गुरु। ॐ ॐ रक्ष रक्ष मां साधकं सपरिवारं रक्ष रक्ष। ॐ सर्वे भद्रवेभ्यो महाघौघाग्नि समवरत विद्युदन्ति कपर्दिना दिव्यं कनकोऽम्बुरुहा विकटमालाधर शितिकण्ठ व्याघ्रजनकृतिभ्रूत कपालकुक्षे केके परमेश्वरप्रिये मम शत्रून् छिन्दि छिन्दि भिन्दि भिन्दि भिन्न भिन्न विदारय विदारय देवपिशाचसुरोरग गरुडगन्धर्वकिन्नरविद्याधर गणलोकपालांश्च हन हन स्तम्भय स्तम्भय। येन मम साधकस्य सपरिवारकस्य शत्रुस्थानानि। ॐ हिलि हिलि निकृन्तय निकृन्तय। ये सर्वदा मम अविद्या कर्म कुर्वन्ति कारयन्ति तेषामविद्यां स्तम्भय स्तम्भय भयस्थानं कीलय कीलय ग्रामं कीलय कीलय देशं कीलय कीलय। ॐ विश्वमूर्ते ततमेहसि। ॐ जं जं जं। ॐ ठः ॐ ठः। मम शत्रूणां विद्यां स्तम्भय स्तम्भय। ॐ जः ॐ जः। ॐ ठः ॐ ठः। मम शत्रूणां शिरस्तम्भय। एवं नेत्रे कर्णौ मुखं कण्ठं पादौ हस्तौ गुह्यमिन्द्राणि कुटुम्बानि एतास्थानं कीलय कीलय ज्ञानं कीलय कीलय। एवं मलदेशां घातय ठः ठः। ॐ सर्वसिद्धे महाभागे साधकस्य सपरिवारकस्य शान्तिं कुरु कुरु स्वाहा। ॐ जः ॐ जः। ॐ ठः ॐ ठः। ॐ हुं फट् फट् स्वाहा। ॐ यं ॐ यं। ॐ रं ॐ रं। ॐ लं ॐ लं। ॐ वं ॐ वं। ॐ हुं फट् फट् स्वाहा। प्रत्यङ्गिरे अमुकस्य साधकस्य सपरिवारकस्य मम रक्षां कुरु कुरु स्वाहा। ॐ जः ॐ जः। ॐ ठः ॐ ठः। ॐ हुं फट् फट् स्वाहा। ॐ नमो भगवते वेतालिनी दुष्टचण्डालिनी त्रिशूलवज्राङ्कुशधारिणी सुधीरमांसभक्षिणी कपालखट्वाङ्गवज्रासिधारिणी साधकस्य मम शत्रूं दह दह पच पच मथ मथ मर्दय मर्दय तापय तापय शोषय शोषय उत्सादय उत्सादय विध्वंसय विध्वंसय विदारय विदारय हन हन बल बल धम धम सर्वदुष्टसत्त्वान् नाशय नाशय। तं ग्रस पिब पिब। ॐ फट् स्वाहा। ॐ दंष्ट्राकरालिनी मम साधकस्य सपरिवारकस्य मन्त्र तन्त्र यन्त्र विष चूर्ण शस्त्राभिचार सर्वोपद्रवादि येन कृतं कारितं कुरुते कारयति करिष्यति वा तान् सर्वान् दुष्टान् हन हन प्रत्यङ्गिरे भक्ष भक्ष मां साधकं सपरिवारस्य रक्ष रक्ष स्वाहा। ॐ स्प्रें स्प्रें हुं फट् स्वाहा स्वाहा। ॐ ब्रह्माणि माहेश्वरी कौमारी नारसिंहे वैष्णवी वाराही इंद्राणी चामुंडा चंडिका सुंदरी। ॐ ऐं ह्रीं श्रीं ब्रह्माणि। मम शिरसि रक्ष रक्षां कुरु कुरु स्वाहा। ॐ ॐ फट् फट् स्वाहा। ॐ ॐ ॐ ॐ ॐ ऐं ह्रीं श्रीं माहेश्वरी मम नेत्रे रक्ष रक्ष स्वाहा। ॐ स्प्रें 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 हुं हुं फट् फट् स्वाहा। ॐ ॐ ॐ ॐ ॐ ऐं ह्रीं श्रीं कौमारी मम वक्त्रं रक्ष रक्ष स्वाहा। ॐ ॐ स्प्रें स्प्रें हुं हुं फट् फट् स्वाहा। ॐ ॐ ॐ ॐ ॐ ऐं ह्रीं श्रीं नारसिंहे मम बाहू रक्ष रक्ष स्वाहा। ॐ ॐ स्प्रें स्प्रें हुं हुं फट् फट् स्वाहा। ॐ ऐं ह्रीं श्रीं कौमारी मम वक्त्रं रक्ष रक्ष स्वाहा। ॐ स्प्रें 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 हुं हुं फट् फट् स्वाहा। ॐ ॐ ॐ ॐ ॐ ऐं ह्रीं श्रीं नारसिंहे मम बाहू रक्ष रक्ष स्वाहा। ॐ ॐ स्प्रें स्प्रें हुं हुं फट् फट् स्वाहा। ॐ ॐ ॐ ॐ ॐ ऐं ह्रीं श्रीं वैष्णवे मम हृदयं रक्ष रक्ष स्वाहा। ॐ ॐ स्प्रें स्प्रें हुं हुं फट् फट् स्वाहा। ॐ ॐ ॐ ऐं ह्रीं श्रीं वाराहे मम कण्ठं रक्ष रक्ष स्वाहा। ॐ ॐ स्प्रें स्प्रें हुं हुं फट् फट् स्वाहा। ॐ ॐ ॐ ॐ ॐ ऐं ह्रीं श्रीं इन्द्राणी मम नाभिं रक्ष रक्ष स्वाहा। ॐ ॐ ॐ स्प्रें स्प्रें हुं हुं फट् स्वाहा। ॐ ॐ ॐ ॐ ऐं ह्रीं श्रीं चामुण्डे मम गुह्यं रक्ष रक्ष स्वाहा। ॐ ॐ स्प्रें स्प्रें हुं हुं फट् फट् स्वाहा। ॐ ॐ ॐ ॐ ॐ ऐं ह्रीं श्रीं चण्डिके मम जिह्वे रक्ष रक्ष मां स्वाहा। ॐ ॐ स्प्रें स्प्रें हुं हुं फट् स्वाहा। ॐ ॐ ॐ ॐ ऐं ह्रीं श्रीं सुन्दरी मम पादौ रक्ष रक्ष स्वाहा। ॐ ॐ स्प्रें स्प्रें हुं फट् स्वाहा। ॐ ॐ ॐ ॐ ॐ ऐं ह्रीं श्रीं प्रत्यङ्गिरे मम सर्वाङ्गं रक्ष रक्ष स्वाहा। स्तम्भिनी मिहिनी चैव जृम्भिनी द्राविणी तथा क्षोभिणी ब्राह्मणी रौद्री तथा संहारिणी तथा शक्तयः क्रमयोगेन शत्रुपक्षे निषेविताः साधिता साधकाग्रेन्द्र सर्वशत्रुविनाशिकाः। ॐ स्तम्भिनी स्प्रें स्प्रें मम शत्रुं स्तम्भय स्तम्भय। ॐ मोहिनी स्प्रें स्प्रें मम शत्रुन्मोहय मोहय। ॐ जृम्भिनी स्प्रें स्प्रें मम शत्रुं जृम्भय जृम्भय। ॐ द्राविणी स्प्रें स्प्रें मम शत्रुं द्रावय द्रावय। ॐ क्षोभिणी स्प्रें स्प्रें मम शत्रुं क्षोभय क्षोभय। ॐ भ्रामरी स्प्रें स्प्रें मम शत्रुं भ्रामय भ्रामय। ॐ रौद्रिणी स्प्रें स्प्रें मम शत्रुं दारय दारय। ॐ संहारिणी स्प्रें स्प्रें मम शत्रुं संहारय संहारय। ॐ ॐ प्रत्यङ्गिरे स्प्रें स्प्रें कटदंष्ट्रे ह्रीं स्प्रें स्प्रें हेत्कारिणी मम शत्रून् छेदय छेदय खादय खादय सर्वदुष्टान् मारय मारय। खड्गेन छिन्दि छिन्दि भिन्दि भिन्दि कीलि कीलि किचि किचि पिब पिब रुधिरं स्प्रौं स्प्रौं काली काली महाकाली भ्रां ह्रीं फट् अष्टोत्तरशतं जापो मन्त्रास्याय प्रकृतिताः। ऋषयस्तु भैरवो नाम छन्दोनुष्टप्रकृतितं देवतादिशिकेरुक्ता नाम्नां प्रत्यङ्गिरेति च कूर्चवीर्यषडङ्गानि कल्पजे साधकोत्तमाः। बीजमन्त्रे जिधायैव चिताग्रौ तु क्षपेत्ततः सर्वे कृष्णोपचारैस्तु ध्यादेत् वैकालिकां शुभाम्। ऊर्ध्वं करालडमरुं त्रिशूलं संभिविञ्चन्द्रा कलावतं सा गघ्नोरकेशिशतः भीमदंष्ट्रा भूते भवेयं मम भद्रकाली। एवं ध्यात्वा जपे मन्त्रं विषं तेवतिवासरं शत्रूणां नाशनं हेतात् प्रकरोक्तं सुनिश्चितः। अष्टम्यामर्धरात्रौ च शरत्काले महानिशे। अवाहिता चैव काले त्वत्तत्क्षणात् सिद्धिदा भवेत्। सर्वोपहारसम्पन्ना वस्त्ररत्नफलादिभिः पुष्पैश्च रक्तवर्णैश्च ध्यायेत् कालीं कलापराम्। वर्षां दुर्गम् अजम्मेषं मृगवातं तथा विधि दद्यात् पूर्वं महाशान्ये जपं पश्चात् समापरेत। असत्मा सिद्धता काले सत्यं सत्यं वदाम्यहं मूलमन्त्रेण रात्रौ चोत् कुर्यातिति समाहितः। मसूरीलाजानैश्चैव सर्पैर्वै मानवो भवेत्। महाभये गदे चैव न भयं विद्यते क्वचित्। पिण्डं समादाय गोलकं कारयेत् ततः मध्ये नामाङ्कितं कृत्वा शत्रूणां पुत्तले ततः। एकायितं जपं कृत्वा त्रिरात्रं मरणं रिपोः। महाज्वाला भवेत् तस्य सप्तताम्रशलाकया गुरुद्वारे प्रविन्यस्य सप्ताहान्मरणो रिपोः। विद्यनामुत्तवा विद्या पठिता पठिता नरैः लिखित्वा च करौ कण्ठे बाहो शिरसि धारयेत्। मुच्यते सर्वपापेभ्यो नापमृत्युः कदाचनः। ॐ नमः सहस्रसूर्येक्षणाय आदिरूपाय नमः। परमभूताय नमः। पुरुहूताय नमः। महासुखाय नमः। महाव्यापिने नमः। महेश्वराय नमः। जगच्चिन्ताय नमः। शान्ताय नमः। सर्वव्यापिने नमः। शङ्कराय नमः। महाघोषाभिघोषाय नमः। ॐ ॐ महाप्रभावं दर्शय दर्शय मम शत्रुं नाशय नाशय। ॐ ॐ हिलि हिलि। ॐ ॐ ॐ मिलि मिलि। ॐ ॐ ॐ भुवि भुवि। विद्युतजिह्वे मम शत्रून् दह दह। ज्वल ज्वल बन्ध बन्ध मथ मथ प्रध्वंसय प्रध्वंसय विनाशय विनाशय। ॐ ग्रस ग्रस पिब पिब नाशय नाशय द्रावय द्रावय त्रासय त्रासय दारय दारय विदारय विदारय। रक्ष त्वत्ममस्मां रक्षां गुरु गुरु। ॐ ॐ रक्ष रक्ष मां साधकं सपरिवारं रक्ष रक्ष। ॐ सर्वे भद्रवेभ्यो महाघौघाग्नि तमवरत विद्युदन्ति कपर्दिना दिव्यं कनकोऽम्बुरुहा विकटमालाधर शितिकण्ठ व्याघ्रजनकृतिभ्रूत कपालकुक्षे केके परमेश्वरप्रिये मम शत्रून् छिन्दि छिन्दि भिन्दि भिन्दि भिन्न भिन्न विदारय विदारय देवपिशाच सुरोरग गरुडगन्धर्व किन्नर विद्याधर गणलोकपालांश्च हन हन स्तंभय स्तंभय। येन मम साधकस्य सपरिवारकस्य शत्रुस्थानानि। ॐ हिलि हिलि निकृन्तय निकृन्तय। ये सर्वदा मम अविद्या कर्म कुर्वन्ति कारयन्ति तेषां विद्यां स्तंभय स्तंभय। भयस्थानं कीलय कीलय ग्रामं कीलय कीलय देशं कीलय कीलय। ॐ विश्वमूर्ते ततमेहसि। ॐ जं जं जं। ॐ ठः ॐ ठः। मम शत्रूणां विद्यां स्तंभय स्तंभय। ॐ जः ॐ जः। ॐ ठः ॐ ठः। मम शत्रूणां शिरस्तंभय। एवं नेत्रे कर्णौ मुखं कण्ठं पादौ हस्तौ गुह्यमिन्द्राणि कुटुम्बानि एतास्थानं कीलय कीलय ज्ञानं कीलय कीलय। एवं मलदेशां घातय ठः ठः। ॐ सर्वसिद्धे महाभागे साधकस्य सपरिवारकस्य शान्तिं कुरु कुरु स्वाहा। ॐ जः ॐ जः। ॐ ठः ॐ ठः। ॐ हुं फट् फट् स्वाहा। ॐ यं ॐ यं। ॐ रं ॐ रं। ॐ लं ॐ लं। ॐ वं ॐ वं। ॐ हुं फट् फट् स्वाहा। प्रत्यङ्गिरे। अमुकस्य साधकस्य सपरिवारकस्य मम रक्षां गुरु गुरु स्वाहा। ॐ जः ॐ जः ॐ ठः ॐ ठः ॐ हुं फट् फट् स्वाहा। ॐ नमो भगवते वेतालिनी दुष्टचण्डालिनी त्रिशूलवज्राङ्कुशधारिणी सुधीरमांसभक्षिणी कपालखट्वाङ्गवज्रासिधारिणी साधकस्य मम शत्रूं दह दह पच पच मथ मथ मर्दय मर्दय तापय तापय शोषय शोषय उत्सादय उत्सादय विध्वंसय विध्वंसय विदारय विदारय हन हन बल बल धम धम सर्वदुष्टसत्त्वान् नाशय नाशय तं ग्रस पिब पिब। ॐ फट् स्वाहा। ॐ दंष्ट्राकरालिनी मम साधकस्य सपरिवारकस्य मन्त्र तन्त्र यन्त्र विष चूर्ण शस्त्राभिचार सर्वोपद्रवादि येन कृतं कारितं कुरुते कारयति करिष्यति वा तान् सर्वान् दुष्टान् हन हन प्रत्यङ्गिरे भक्ष भक्ष मां साधकं सपरिवारस्य रक्ष रक्ष स्वाहा। ॐ स्प्रें स्प्रें हुं फट् स्वाहा स्वाहा। ॐ ब्रह्माणि माहेश्वरी कौमारी नारसिंहे वैष्णवी वाराही इंद्राणी चामुंडा चंडिका सुंदरी। ॐ ऐं ह्रीं श्रीं ब्रह्माणि मम शिरसि रक्ष रक्षां गुरु गुरु स्वाहा। ॐ ॐ फट् फट् स्वाहा। ॐ ॐ ॐ ॐ ॐ ऐं ह्रीं श्रीं माहेश्वरी मम नेत्रे रक्ष रक्ष स्वाहा। ॐ स्प्रें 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 हुं हुं फट् फट् स्वाहा। ॐ ॐ ॐ ॐ ॐ ऐं ह्रीं श्रीं कौमारी मम वक्त्रं रक्ष रक्ष स्वाहा। ॐ ॐ स्प्रें स्प्रें हुं हुं फट् फट् स्वाहा। ॐ ॐ ॐ ॐ ॐ ऐं ह्रीं श्रीं नारसिंहे मम बाहू रक्ष रक्ष स्वाहा। ॐ ॐ स्प्रें स्प्रें हुं हुं फट् फट् स्वाहा। ॐ ऐं ह्रीं श्रीं कौमारी मम वक्त्रं रक्ष रक्ष स्वाहा। ॐ स्प्रें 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 हुं हुं फट् फट् स्वाहा। ॐ ॐ ॐ ॐ ॐ ऐं ह्रीं श्रीं नारसिंहे मम बाहू रक्ष रक्ष स्वाहा। ॐ ॐ स्प्रें स्प्रें हुं हुं फट् फट् स्वाहा। ॐ ॐ ॐ ॐ ॐ ऐं ह्रीं श्रीं वैष्णवे मम हृदयं रक्ष रक्ष स्वाहा। ॐ ॐ स्प्रें स्प्रें हुं हुं फट् फट् स्वाहा। ॐ ॐ ॐ ऐं ह्रीं श्रीं वाराही मम कण्ठं रक्ष रक्ष स्वाहा। ॐ ॐ स्प्रें स्प्रें हुं हुं फट् फट् स्वाहा। ॐ ॐ ॐ ॐ ॐ ऐं ह्रीं श्रीं इन्द्राणी मम नाभिं रक्ष रक्ष स्वाहा। ॐ ॐ ॐ स्प्रें स्प्रें हुं हुं फट् स्वाहा। ॐ ॐ ॐ ॐ ऐं ह्रीं श्रीं चामुण्डे मम गुह्यं रक्ष रक्ष स्वाहा। ॐ ॐ स्प्रें स्प्रें हुं हुं फट् फट् स्वाहा। ॐ ॐ ॐ ॐ ॐ ऐं ह्रीं श्रीं चण्डिके मम जिह्वे रक्ष रक्ष मां स्वाहा। ॐ ॐ स्प्रें स्प्रें हुं हुं फट् स्वाहा। ॐ ॐ ॐ ॐ ऐं ह्रीं श्रीं सुन्दरी मम पादौ रक्ष रक्ष स्वाहा। ॐ ॐ स्प्रें स्प्रें हुं फट् स्वाहा। ॐ ॐ ॐ ॐ ॐ ऐं ह्रीं श्रीं प्रत्यङ्गिरे मम सर्वाङ्गं रक्ष रक्ष स्वाहा। स्तम्भिनी मिहिनी चैव जृम्भिनी द्राविणी तथा क्षोभिणी ब्राह्मणी रौद्री तथा संहारिणी तथा शक्तयः क्रमयोगेन शत्रुपक्षे निषेविताः साधिता साधकाग्रेन्द्र सर्वशत्रुविनाशिकाः। ॐ स्तम्भिनी स्प्रें स्प्रें मम शत्रुं स्तम्भय स्तम्भय। ॐ मोहिनी स्प्रें स्प्रें मम शत्रुन्मोहय मोहय। ॐ जृम्भिनी स्प्रें स्प्रें मम शत्रुं जृम्भय जृम्भय। ॐ द्राविणी स्प्रें स्प्रें मम शत्रुं द्रावय द्रावय। ॐ क्षोभिणी स्प्रें स्प्रें मम शत्रुं क्षोभय क्षोभय। ॐ भ्रामरी स्प्रें स्प्रें मम शत्रुं भ्रामय भ्रामय। ॐ रौद्रिणी स्फ्रीं स्फ्रीं मम शत्रून् दारय दारय। ॐ संहारिणी स्फ्रीं स्फ्रीं मम शत्रुं संहारय संहारय। ॐ ॐ प्रत्यङ्गिरे स्फ्रीं स्फ्रीं कटदंष्ट्रे ह्रीं स्फ्रीं स्फ्रीं हेत्कारिणी मम शत्रून् छेदय छेदय खादय खादय सर्वदुष्टान् मारय मारय। खड्गेन छिन्दि छिन्दि भिन्दि भिन्दि कीली कीली किचि किचि पिब पिब रुधिरं स्प्रौं स्प्रौं काली काली महाकाली भ्रां ह्रीं फट्। अष्टोत्तरशतं जापो मन्त्रास्याय प्रकृतिताः ऋषयस्तु भैरवो नाम छन्दोनुष्टप्रकृतितं देवतादिशिकेरुक्ता नाम्नां प्रत्यङ्गिरेति च कूर्चवीर्यषडङ्गानि कल्पजे साधकोत्तमाः। बीजमन्त्रे जिधायैव चिताग्रौ तु क्षपेत्ततः सर्वे कृष्णोपचारैस्तु ध्यादेत् वै कालिकां शुभाम्। ऊर्ध्वं करालडमरुं त्रिशूलं संभिविञ्चन्द्रा कलावतं सा गघ्नोरकेशिशतः भीमदंष्ट्रा भूते भवेयं मम भद्रकाली। एवं ध्यात्वा जपे मन्त्रं विषं तेवतिवासरं शत्रूणां नाशनं हेतत् प्रकरोक्तं सुनिश्चितः। अष्टम्यामर्धरात्रौ च शरत्काले महानिशे अवाहिता चैव काले वत्तक्षणात् सिद्धिदा भवेत्। सर्वोपहारसम्पन्ना वस्त्ररत्नफलादिभिः पुष्पैष्टरक्तवर्णैश्च ध्यायेत् कालीं कलापरां। वर्षां दूर्घम् अजं मृगवातं तथा विधि दद्यात् पूर्वं महाशान्ये जपं पश्चात् समापरेत। असत्मा सिद्धता काले सत्यं सत्यं वदाम्यहं मूलमन्त्रेण रात्रौ चोत् कुर्यातिति समाहितः। मसूरीलाजानैश्चैव सर्पैश्वै मानवो भवेत्। महाभये गदे चैव न भयं विद्यते क्वचित्। पिण्डं समादाय गोलकं कारयेत् ततः मध्ये नामाङ्कितं कृत्वा शत्रूणां पुत्तले ततः। एकायितं जपं कृत्वा त्रिरात्रं मरणं रिपोः। महाज्वाला भवेत् तस्य सप्तताम्रशलाकया गुरुद्वारे प्रविन्यस्य सप्ताहान्मरणो रिपोः। विद्यनामत्यवा विद्या पठिता पठिता नरेः लिखित्वा च करौ कण्ठे बाहो शिरसि धारयेत्। मुच्यते सर्वपापेभ्यो नापमृत्यु कदाचनः।